जगत पूज्ये जगत द्वंद्वे सर्वशक्ति स्वरूपिणी सर्वात्मिके श्री कौमारी जगन्मात नमोस्तुते। त्रिपुरां त्रिगुणाधारां मार्ग ज्ञान स्वरूपिणी त्रैलोक्यवन्दिता देवी त्रिमूर्ति प्रणमाम्यहम्। कालिकां तु कलातीतां कल्याण हृदयां शिवां कल्याण जननी नित्यं कल्याणीं प्रणमाम्यहम्। आनिमादि गुणोदारां मकराकारकक्षुषम् अंतशक्ति भेदां तां कामाक्षी प्रणमाम्यहम्। चण्डवीरां चण्डमायां चण्डमुण्डप्रभञ्जनीं तां नमामि च देवेशीं चण्डिकां चण्डविक्रमां। सुखानन्दकरीं शान्तां सर्वदेवैर्नमस्कृतां सर्वभूतात्मिकां देवीं शाम्भवीं प्रणमाम्यहम्। चण्डवीरां चण्डमायां रक्तबीजप्रभञ्जनीं तां नमामि च देवेशीं कालरात्रिं गुणशालिनीं। सुन्दरीं स्वर्ण सर्वांगीं सुख सौभाग्यदायिनीं संतोषजननीं देवीं महागौरी प्रणमाम्यहम्। दुर्गमे दुस्तरे कार्य भयदुर्ग विनाशिनी प्रणमामि सदा भक्त्या दुर्गा दुर्गतिनाशिनी। अथ अर्गला स्तोत्र। ओम नमश्चंडिकाय। मार्कंडेय उवाच। ओम जयंती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। जय त्वं देवी चामुंडे जय भूतार्ति हारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभ विद्रावी विधात्री वर्धे नमः। रूपं देहि जयं देहि जशो देहि द्विषो जहि। महिषासुरनिर्नाशी भक्तान् सुखदे नमः। रूपं देहि जयं देहि जशो देहि द्विषो जहि। रक्तबीजवदे देवी चण्डमुण्ड विनाशिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि। शुम्भसायव निशुम्भस्य धूर्माक्षस्य च मर्दिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि। अचिन्त्य रूपचरिते सर्वशत्रुविनाशिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि। न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे रूपं देहि जयं देहि जशो देहि द्विषो जहि। स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी रूपं देहि जयं देहि जशो देहि द्विषो जहि। चण्डिके सततं ये त्वां मर्च्यन्ति हि भक्तितः रूपं देहि जयं देहि जशो देहि द्विषो जहि। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि जशो देहि द्विषो जहि। विदेहि द्विषतां नाशं विदेहि बलमुच्चकेः रूपं देहि जयं देहि जशो देहि द्विषो जहि।
विदेहि देवी कल्याणं विदेहि परमां श्रियं रूपं देहि जयं देहि यशो देहि द्विषो जहि सुरासुर शिरोरत्न निघ्रिश्चरणे अंबिके रूपं देहि जयं देहि यशो देहि द्विषो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु रूपं देहि जयं देहि यशो देहि द्विषो जहि प्रचंड दैत्य दर्प गणे चंडिके प्रणताय मे रूपं देहि जयं देहि यशो देहि द्विषो जहि चतुर्भुजे चतुर्वक्त्र संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि कृष्णेन संस्तुते देवी शश्वत भक्त्या सदाम्बिके रूपं देहि जयं देहि यशो देहि द्विषो जहि हिमाचल सुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि इंद्राणीपति सद भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी प्रचंड दोर्दंड दैत्य दर्प विनाशिनी रूपं देहि जयं देहि यशो देहि द्विषो जहि देवी भक्त जनों धाम तथानंदोदयंबिके रूपं देहि जयं देहि यशो देहि द्विषो जहि पत्नी मनोरमा देवी मनोवृतानुसारिणीं तारिणीं दुर्ग संसार सागरस्य कुलोद्भवाम् इदं स्तोत्रं पठित्वां तु महास्तोत्रं पठे नरः स तु सप्तशती संख्या वरमाप्नोति संपदाम् निशुम्भ शुम्भ मर्दिनीं प्रचंड मुंड खंडिनीं वने रणे प्रकाशिनीं भजामि विंध्यवासिनीं त्रिशूल रत्नधारिणीं धरा विघातहारिणीं ग्रहे ग्रहे निवासिनीं भजामि विंध्यवासिनीं दरिद्र दुख हारिणीं सतां विभूतिकारिणीं वियोग शोक हारिणीं भजामि विंध्यवासिनीं लसत्सुलोल लोचनां लतां सदा वरप्रदां कपालशूलधारिणीं भजामि विंध्यवासिनीं करे मुदा गदाधरां शिवां शिवप्रदायिनीं वरावराननां शुभां भजामि विंध्यवासिनीं ऋषीन्द्रजामिना प्रदास्य रूपधारिणीं जले स्थले निवासिनीं भजामि विंध्यवासिनीं विशिष्ट सृष्टिकारिणीं विशाल रूपधारिणीं महोदरां विशालिनीं भजामि विंध्यवासिनीं पुरन्दरादिसेवितां मुरादिवंशखण्डिनीं विशुद्ध बुद्धिकारिणीं भजामि विंध्यवासिनीं कञ्जातपत्राय तिलोचनाय कर्णावतंसोज्ज्वलकुण्डलाय कारुण्यपात्राय सुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय विद्युत्निभाम्बुधसुविग्रहाय विद्याधरे संस्तुत सद्गुणाय वीरावताराय विरोधिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय संसक्त दिव्यायुधकार्मुकाय समुद्रगर्वा
पहरायुधाय सुग्रीवमित्राय सुरारिहन्त्रे नमोऽस्तु रामाय सलक्ष्मणाय पीताम्बरालङ्कृतमध्यकाय पितामहेन्द्रामरवन्दिताय पित्रे सभक्तस्य जनस्य मात्रे नमोऽस्तु रामाय सलक्ष्मणाय नमो नमस्ते किलपूजिताय नमो नमश्चन्द्रनिबाननाय नमो नमस्ते रघुवंशजाय नमोऽस्तु रामाय सलक्ष्मणाय इमानि पंचरत्नानि त्रियसन्ध्यं यः पठे नरा सर्वपाप विनिर्मुक्ता स याति परमां गतिम्। ओम ततः स तुलसीदासा सस्मार रघुनंदनम हनुमन्तं तत्पुरस्तात् तुष्टाव भक्तरक्षणं धनुर्बाणधरो वीरः सीता लक्ष्मण संयुतः रामचंद्र सहायो मां किं करिष्यत् युजं मम। ओम हनुमानञ्जनी सूनो वायुपुत्रो महाबलः महालांगुल निक्षेपे निहताखिल राक्षसः श्रीराम हृदयानंद विपत्तो शरणं तव लक्ष्मणे निहिते भूमो नीत्वा द्रोणाचलं युतम् यया जीवित्वा नाद्य ता शक्तिं प्रगटिं कुरु येन लंकेश्वरो वीरो निशंकः विजित्स्त्वया दुर्निरीक्ष्योऽपि देवानि तद्बलं दर्शयादुना यया लंका प्रविश्य त्वं ज्ञातवान् जानकी स्वयं रावणतः पुरेत्युप्रेतां बुद्धिं प्रकटीकुरु रुद्रावतार भक्तार्ति विमोचन महाभुज कपिराज प्रसन्स्त्वं शरणं तव रक्ष माम्। इत्यष्टकं हनुमतः यः पठेत् श्रद्धयान्वितः सर्वकष्टविनिर्मुक्तो लभते वाञ्छितफलम्। ग्रहभूतार्दिते घोरे रणे राजभयेथवा त्रिवारं पठेन्नाथ शीघ्रं नरो मुच्येत संकटात्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते सप्ताश्वर रत्मारूढ़ं प्रचंडं कश्यपात्मजं श्वेतपदं धरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रत्मारूढ़ं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यश्च महाशूरं ब्रह्मा विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। प्रहितं तेजः पुञ्ज च वायु आकाशमेव च प्रभुतं सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्दूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठे नित्यं ग्रहपीडा प्रणाशनम्। अपुत्रो लभते पुत्रं दारिद्र्यो धनवान् भवेत्। अमीशं मधुपानं च ये करोति रवेर्दिने सप्तजन्म भवेत् रोगी जन्म जन्म दरिद्रता। स्त्री तैल मधुमासानि ये तजन्ति रवेर्दिने
न व्याधि शोक दरिद्र्यं सूर्यलोकं च गच्छति। श्री गणेशाय नमः। धनदाया महाविद्या कथिता न प्रकाशिता इदानीं श्रोतुमिच्छामि कवचं पूर्वसूचितम्। शिव उवाच शृणु देवी प्रवक्ष्यामि कवचं मन्त्रविग्रहम् सारतरं देवी कवचं मन्मुखोदितम्। धनदा कवचस्यास्य कुबेर ऋषिरीरितः पंक्तिश्छन्दो देवता च धनदा सिद्धिदा सदा। धर्मार्थ काम मोक्षेषु विनियोगः प्रकीर्तितः। धम बीजं मे शिरः पातु हिम बीज मे ललाटकम्। श्री बीजं मे मुखं पातु रकारं हृदिमेव तु। तीकारं पातु जठरं प्रिकारं पृष्ठतोऽवतु। येकारं यङ्योर्युग्मे स्वाकारं पादयोर्युगे शीर्षादिपादपर्यन्तम् आकारं सर्वतोऽवतु। इत्येतत् कथितं कान्ते कवचं सर्वसिद्धिदम्। गुरुभ्यर्च विधिवत् कवचं परपठेद्यति। शतवर्ष सहस्राणाम पूज्यः फलमाप्नुयात्। गुरुपूजां विना देवी नहि सिद्धिः प्रजायते। गुरुपूजात् परो भूत्वा कवचं परपठेत् ततः सर्वसिद्धियुतो भूत्वा विचरेद् भैरवो यदा। प्रातः काले पठेद्यस्तु मंत्रजाप पुरःसरं सोऽभीष्टुलमाप्नोति सत्यं सत्यं न संशयः। पूजा काले पठेद्यस्तु देवीं ध्यात्वा हृदयम्बुजे षण्मासाभ्यन्तरे सिद्धिर्नात्र कार्यविचारणा। सायंकाले पठेद्यस्तु स शिवो नात्र संशयः। भुजं विलिख्य गुटिकां स्वर्णस्थां धारयद्यदि। पुरुषो दक्षिणे बाहो जोषिद्वाम भुजे तथा। मा सर्वसिद्धियुति भूत्वा धनवान् पुत्रवान् भवेत्। इदं कवचमज्ञात्वा यो जपेद धनधाम शुभे शस्त्रघातमवाप्नोति सोचिरान् मृत्युमाप्नुयात्। कवचेनावृतो नित्यं यो हि यत्रैव गच्छति तत्रैव स महादेवी सम्पूज्यो नात्र संशयः।